कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये। वृंदाय तुलसी दिव्यै प्रियायै केशवस्य च विष्णु भक्ति प्रदे देवी सत्यव्रत्यै नमो नमः। आज मोक्षदा एकादशी तिथि, साथ में भगवान श्री कृष्ण चंद्र के मुखविगलित श्रीमद् भगवद गीता की आज प्रादुर्भाव तिथि है, जो कि ये संसार में गीता जयंती के नाम से परम विख्यात है। इसलिए आज के दिन विशेष रूप से श्रीमद् भगवद गीता के महात्म्यों को श्रवण करना चाहिए। संपूर्ण श्रीमद् भगवद गीता के श्लोकों का उच्चारण करना चाहिए और वास्तव में श्रीमद् भगवद गीता के महात्म्यों को वाणी के द्वारा वर्णन करने में किसी का भी सामर्थ्य कभी अंत नहीं पा सकता है, कभी इसका अंत नहीं आता है। क्यों? क्योंकि श्रीमद् भगवद गीता के एक एक श्लोक में, एक एक शब्द में प्रतिदिन नए नए भाव उत्पन्न होते रहते हैं। इसी से ये सदैव नव नवायमान, हमेशा नवीन बना रहता है। और यदि कोई भक्त एकाग्र चित्त से, अनन्य चित्त से, श्रद्धा से युक्त होकर के, भक्ति से युक्त होकर के श्रीमद् भगवद गीता के इन विचारों को, इन श्लोकों को विचार करे, तो पद पद में उनको परम रहस्य का अनुभूत होगा। प्रत्यक्ष रूप से परम रहस्य उनको प्रतीत होगा। जैसे कि भगवान के गुण, भगवान के प्रभाव, भगवान के लीला, बोलते ये सभी के मर्म का वर्णन जिस प्रकार श्रीमद् भगवद गीता में पुंखानुपुंख रूप से किया गया है, दूसरे किसी शास्त्र में उस प्रकार का वर्णन नहीं है। संपूर्ण ग्रंथ में केवल भगवान के विषय में ही किसी भी ग्रंथ में प्राप्त करना बड़ा कठिन है, जैसे श्रीमद् भगवद गीता में प्राप्त होता है। इसलिए भगवान ने श्रीमद् भगवद गीता रूप ऐसा एक अनुपमेय रत्न इस जगत के जीवों को प्रदान किया, जो कि उनके कल्याण का परम और चरम मार्ग है, जिसके एक शब्द भी भगवत चिंतन से रहित नहीं है, खाली नहीं गया है। इसलिए श्री वेदव्यास मुनि जी ने श्री गीतोपनिषद के महात्म्य में श्रीमद् महाभारत में वर्णन किया है। गीता सुगीता कर्तव्या किमन्ये शास्त्र विस्तरे या स्वयं पद्मनाभस्य मुख पद्मनिसृता। ये गीता को ये सुगीता करने योग्य है, अर्थात श्रीमद् भगवद गीता को बड़े भाव से, श्रद्धा से, भक्ति से इनका यदि पढ़ें, अध्ययन करें, तो इसके अर्थ सहित भाव अंतःकरण में अपने आप प्रकाशित हो जाता है। भले ही कोई संस्कृत ना जाने, संस्कृत के शब्द अर्थ को ना जाने, परंतु भगवान के मुख निगलित, मुख विश्रुत ये शब्दार्थ होने के कारण
श्रद्धा भक्ति से युक्त होकर के जो इसको प्रयास करता है श्रवण करने का, अध्ययन करने का, उसके हृदय में अवश्य भगवत भक्ति प्राप्त होती है। इसलिए ये श्रीमद् भगवत गीता जो कि स्वयं भगवान या स्वयं पद्मनाभस्य मुख पद्माद विनिश्रिता, भगवान पद्मनाभ भगवान श्री विष्णु के मुखार बिंद से निकली हुई है, तो फिर दूसरे शास्त्रों की आलोचना करने की कोई विशेष प्रयोजन नहीं है। स्वयं भगवान ने इसके महात्म्य का वर्णन किया है। इसलिए आइए आज गीता जयंती के उपलक्ष्य में हम लोग संपूर्ण श्रीमद् भगवद गीता के 700 श्लोक को पारायण करने का, पूजन करने का, अर्चन करने का प्रयास करेंगे। आप सभी लोग श्रीमद् भागवत गीता ले लीजिए। ओम शांताकारं भुजगशयनं पद्मनाभं सुरेशं विश्वाधारं गगनसदृशं मेघवर्णं शुभांगं लक्ष्मीकान्तं कमलनयनं योगिभिर्ध्यानगम्यं वन्दे विष्णुभवभयहरं सर्वलोकैकनाथं यं ब्रह्मा वरुणेन्द्ररुद्रमरुतः स्तुन्वन्ति दिव्यैस्तवैर्वेदै साङ्गपदक्रमोपनिषदैर्गायन्ति यं सामगः ध्यानावस्थि तत्तद्गतेन मनसा पश्यन्ति यं योगिनो यस्यान्तं न विदुः सुरासुरगणा देवाय तस्मै नमः। वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुं। गीताशास्त्रमिदं पुण्यं य पठेत् प्रजतः पुमान् विष्णोः पदमवाप्नोति भयशोकादिवर्जितः। गीताध्ययनशीलस्य प्राणायामपरस्य च नैव सन्ति हि पापानि पूर्वजन्मकृतानि च। मलनिर्मोचनं पुंसां जलस्नानं दिने दिने सकृद्गीताम्भसि स्नानं संसारमलनाशनं। गीता सुगीता कर्तव्या किमन्य हि शास्त्रविस्तरे या स्वयं पद्मनाभस्य मुखपद्माद् विनिःसृता। भारतामृतसर्वस्वं विष्णोर्वक्त्राद्विनिःसृतं गीता गंगोदकं पीत्वा पुनर्जन्म न विद्यते। सर्वोपनिषदो गावो दुग्धा गोपालनंदनः पार्थो वत्सः सुधीर्भोक्ता दुग्धं गीतामृतं महत्। एकं शास्त्रं देवकीपुत्र गीतं मेको देवो देवकीपुत्र एव एको मंत्रस्तस्य नामानि यानि कर्माप्यकं तस्य देवस्य सेवा। श्रीमद् भगवद गीता अथ प्रथम अध्याय। धृतराष्ट्र उवाच धर्मक्षेत्रे कुरुक्षेत्रे समवेतायुयुत्सवः मामकः पांडवाश्चैव किमकुर्वत संजय। संजय उवाच
दृष्ट्वा तु पाण्डवानीकं व्यूढ़ं दुर्योधनस्तदा आचार्यम् उपसंगम्य राजा वचनम अब्रवीद। अंदर वाला बंद कर दो, इसको बोल दो। पश्यैतां पाण्डुपुत्राणाम् आचार्यं महतीं चमुं व्यूढ़ा द्रुपदपुत्रेण तव शिष्येण धीमताम् अत्र शूरमहेश्वासा भीमार्जुन समायुधिः युयुधानो विराटश्च द्रुपदश्च महारथः धृष्टकेतुश्च कीतानः काशीराजश्च वीर्यवान् पुरुजित् कुन्तिभोजश्च शैव्यश्च नरपुङ्गवः योधामन्युश्च विक्रान्त उत्तमौजाश्च वीर्यवान् सौभद्रो द्रुपदेयाश्च सर्व एव महारथान् अस्माकं तु विशिष्टाये तान्निबोधद्विजोत्तमं नायका मम सैन्यस्य संज्ञार्थं ताम्रविमिते भवान् भीष्मश्च कर्णश्च कृपश्च समितिञ्जयः अश्वत्थामविकर्णश्च सोमदत्तेस्तथैव च अन्ये च बहवः सुरा मदर्थे त्यक्तजीविताः नानाशास्त्रप्रहरणा सर्वे युद्धविशारदाः अपर्याप्तं तदस्माकं बलं भीष्माभिरक्षितं पर्याप्तं त्वितमेतेषां बलं भीमाभिरक्षितम् अयनेषु च सर्वेषु यथा भागमवस्थिताः भीष्मम् एव अभिरक्ष्यन्तु भवन्तः सर्व एव हि तस्य संजनयन् हर्षं कुरु वृद्धपितामहं सिंहनादं विनद्योच्चे शङ्खं दद्ध्वो प्रतापवान् ततः शङ्खश्च भैर्यश्च पणवानखगोमुखः सहसैवाभ्यहन्यन्त सशब्दस्तुमुलो अभवत् ततः सेतिर्हैर्युक्ते महति स्यन्दने स्थितो माधवः पाण्डवश्चैव दिव्यौ शङ्खौ प्रदध्मतो पाञ्चजन्यं ऋषिकेशो देवदत्तं धनञ्जयः पौण्ड्रं दद्मो महाशङ्खं भीमकर्मा वृकोदरः अनन्तविजयं राजा कुन्तीपुत्रो युधिष्ठिरः नकुलः सहदेवश्च सुघोषमणिपुष्पको काश्यश्च परमेश्वासः श्रीखण्डी च महारथः धृष्टद्युम्नो विराटश्च सात्यकिश्च पराजितः द्रुपदो द्रुपदेयाश्च सर्वशः पृथिवीपते सौभद्रश्च महाबाहु शङ्खादध्मो पृथक् पृथक् सघोषोधास्त्रराष्ट्राणां हृदयानि व्यदारयद् नभश्च पृथिवीं चैव तुमुलोऽभ्यनुनादयन् अथ व्यवसितान् दृष्ट्वा धार्तराष्ट्रान् कपिध्वजः प्रवृते शस्त्रसम्पाते धनुरुद्यम्य पाण्डवः ऋषिकेशं तदा वाक्यम् इदमाह महीपते। अर्जुन उवाच शनयोरुभयोर्मध्ये रथं स्थापयाम्यच्युतं यावत्तान् निरीक्ष्य अहं योद्धुकामान् अवस्थितान् कर्मया सह बोद्धव्यम् अस्मिन् रणसमुद्यमे योत्स्यमानम् अवीक्ष्य अहं य इति अत्र समागताः धार्तराष्ट्रस्य दुर्बुद्धे युद्धे प्रियचिकीर्षवः। संजय उवाच एवं मुक्तो हृषिकेशो गूढाकेशेन भारत शनयोरुभयोर्मध्ये स्थापयित्वा रथोत्तमं भीष्मद्रोणप्रमुखतः सर्वेषां च महीक्षिताम् उवाच पार्थ पश्येतान् शवमेतान् कुरुनिते तत्रापश्य स्थितान् पार्थ पितॄनथ पितामहान् आचार्यान् मातुलान् भ्रातॄन् पुत्रान् पौत्रान् सखींस्तथा श्वशुरः सुहृदश्चैव शनयोरुभयोरपि तान् समीक्ष्य स कौन्तेयः सर्वान् बन्धून् अवस्थितान् कृपया परयाविष्टो विषिदन्तम् इदम् अब्रवीत्। अर्जुन उवाच दृष्ट्वैमं स्वजनं कृष्ण युजुत्सुं समुपस्थितं सिदन्ति मम गात्राणि मुखं च परिशुष्यति वेपतुश्च शरीरे मे रोमहर्षश्च जायते गाण्डीवं स्रसते हस्ता त्यक्चैव परिदह्यते
न च शक्नोमि अवस्थातुं भ्रमतीव च मे मनः निमित्तानि च पश्यामि विपरीतानि केशव न च श्रेयो अनुपश्यामि हत्वा स्वजनमाहवे न कांक्षे विजयं कृष्णं न च राज्यं सुखानि च किं नो राज्येन गोविन्द किं भोगैर्जीवितेन वा यशाम् अर्थे काङ्क्षितं नो राज्यं भोगः सुखानि च त इमे अवस्थिता युद्धे प्राणं त्यक्त्वा धनानि च आचार्यः पितरः पुत्रस्तथैव च पितामहः मातुलः श्वशुरः पुत्रः श्यालः सम्बन्धिनस्तथा एतान्न हन्तुमिच्छामि घ्नतोऽपि मधुसूदनम् अपि त्रैलोक्यराजस्य हेतुः किं नो महि कृते निहत्य धार्तराष्ट्रान्नः का प्रीतिः स्यात् जनार्दनं पापम् एव आश्रयेत् अस्माद् हत्वेत आततायिनः तस्मान् अर्हा वयं हन्तुं धार्तराष्ट्रान् स्वबान्धवान् स्वजनं हि कथं हत्वा सुखिनः स्याम माधव यद्यपेते न पश्यन्ति लोभोपहतचेतसः कुलक्षयं कृतं दोषं मित्रद्रोहे च पातकं कथं च ज्ञेयमस्माभिः पापात् अस्मात् निवर्तितुं कुलक्षयकृतं दोषं प्रपश्यद्भिः जनार्दनम् कुलक्षये प्रणश्यन्ति कुलधर्मः सनातनः धर्मे नष्टे कुलं कृत्स्नम् अधर्मो अभिभवत्युतम् अधर्माभिभवात् कृष्ण प्रदुष्यन्ति कुलस्त्रियः स्त्रीषु दृष्टासु वाष्णेय जायते वर्णशङ्करः शङ्करो नरकायैव कुलघ्नानां कुलस्य च पतन्ति पितरो येषां लुप्तपिण्डोदकक्रियाः दोषैरेतैः कुलघ्नानां वर्णशङ्करकारकैः उत्साद्यन्ते जातिधर्मः कुलधर्माश्च शाश्वतः उत्सन्नकुलधर्माणां मनुष्याणां धनञ्जयं नरके अन्यतं वासो भवति इति अनुशुश्रुमः अहोवत महत्पापं कर्तुं व्यवसिता वयं यद् राज्यसुखलोभेन हन्तुं स्वजनमुद्यतः यदि माम अप्रतीकारन् अशस्त्रं शस्त्रपाणयः धार्तराष्ट्रारणे हन्यो तन्मे क्षेमतरं भवेत्। संजय उवाच एवं उक्त्वा अर्जुनः सांख्ये रथोपस्थ उपाविशद विसृज्य सशरं चापं शोकसंविघ्नमानसः। ओम तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अर्जुन विषाद योगो नाम प्रथमो अध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथो द्वितीय अध्याय। संजय उवाच तं तथा कृपयाविष्टम् अश्रुपूर्णं कुलेक्षणं विषीदन्तमिदं वाक्यम् उवाच मधुसूदनः। श्रीभगवानुवाच कृतस्त्वा कस्मलम् इदं विषमे समुपस्थितम् अनार्जं दुष्टमसर्ग्यम् अकृतिं करमर्जुनं क्लेव्यं मास्मगमः पार्थ न एतत्त्वयि उपपद्यते क्षुद्रं हृदय दौर्बल्यं त्यक्तोत्तिष्ठ परं तप। अर्जुन उवाच कथं भीष्ममहं संख्ये द्रोणं च मधुसूदनं ईशुभिः प्रतियोत्स्यामि पूजा अर्हौ अरिसूदनं। गुरून् हत्वा हि महानुभावान् श्रेयभक्तुं भक्ष्यमपीह लोके हत्वार्थकामांस्तु गुरुर्निहैव भुञ्जीय भोगान् रुधिरप्रदिग्धान्। न चेतदिद्मः कतरन्नु गर्यो यद्वा जयेम यदि वा न जयेयुः यानेव हत्वा न जिजीविषाम स्ते अवस्थितः प्रमुखे धार्तराष्ट्रां। कार्पण्यदोषोपहतः स्वभावः पृच्छामि त्वां धर्मसम्मूढचेतः यत् श्रेयः स्यात् निश्चितं ब्रूहि तन्मे शिष्यते अहं साधिमां त्वां प्रपन्नाम्।
न हि प्रपश्यामि ममापनुद्याद् यत्शोकमुत्शोषणमिन्द्रियाणाम् अवाप्य भूमा वसपत्ररुद्धं राज्यं सुराणामपि चाधिपत्यं। संजय उवाच एवम् उक्त्वा हृषिकेशं गूढकेशः परं तपं न यत्स्य इति गोविन्दम् उक्त्वा तूष्णीं बभूवः। तमुवाच हृषिकेशः प्रहसन्निव भारत शनयोरुभयोर्मध्ये विषीदन्तमिदं वचः। द्वितीय अध्याय 11वां नंबर श्लोक। अशोच्यान् अन्वशोचस्त्वं प्रज्ञावादांश्च भाषसे गतासु न गतासुंश्च नानुशोचन्ति पंडिताः। न तेवाहं जातु नाशं न त्वं नेमे जनाधिपाः न चैव न भविष्यामः सर्वे वयमतः परं। देहिनो अस्मिन् यथा देहे कौमारं यौवनं जरां तथा देहान्तरप्राप्ति धीरस्तत्र न मुह्यति। मात्रा स्पर्शास्तु कौन्तेयं शीतोष्ण सुखदुःखदः आगमापायिनो अनित्या स्तां तितिक्षस्व भारत। यं हि न व्यथयन्ते ते पुरुषं पुरुषार्षभं समदुःखसुखं धीरं सुअमृतत्वाय कल्पते। न सतो विद्यते भावो न भावो विद्यते सतः उभयोरपि दृष्टोऽन्तः स्तनयो तत्त्वदर्शिभिः। अविनाशि तु तद्विद्धि येन सर्वमिदं ततं विनाशम् अव्ययस्यास्य न कश्चित् कर्तुमर्हति। अन्तवन्त इमे देहा नित्यसुक्ताः शरीरिणः अनाशिनो अप्रमेयस्य तस्मात् युध्यस्व भारत। यैनं वेत्ति हन्तारं यश्चैनं मन्यते हतम् उभौ तौ न विजानीतो नायं हन्ते न हन्यते। न जायते म्रियते वा कदाचित् नायं भूत्वा भवितवा न भूय। अयो नित्यः शाश्वतो अयं पुराणो न हन्यते हन्यमाने शरीरे। वेदा विनाशिनं नित्यं यैनम् अजमव्ययं कथं स पुरुषः पार्थ कं घातयति हन्तिकं। वासांसि जीर्णानि यथा विहाय नवानि गृह्णाति नरोपराणि तथा शरीराणि विहाय जीर्णानि नन्यानि संजाति नवानि देहि। नैनं छिन्दन्ति शस्त्राणि नैनं दहति पावकः न चैनं क्लेदयन्ति आपो न शोषयति मारुतः। अच्छेद्यो अयमदाह्यो अयमक्लेद्यो अशस्य एव च नित्यः सर्वगतः स्थाणुरो अचलो अयं सनातनः। अव्यक्तो अयमचिन्त्यो अयं विकार्यो अयमुच्यते तस्मादेवं विदित्वेनं नानुशोचितुमर्हसि। अथ चैनं नित्यजातं नित्यं वा मन्यते मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि। जातस्य हि ध्रुवो मृत्यु ध्रुवं जन्ममृतस्य च तस्मादपरिहार्ये अर्थे न त्वं शोचितुमर्हसि। अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तानि धनान्यैव तत्र का परिदेवनाम्। आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद् वदति तथैव चान्यः। आश्चर्यवत् चैव अन्यः शृणोति श्रुत्वापि न वेद न चैव कश्चित्। देहे नित्य अबध्यो अयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि। स्वधर्मम् अपि चावेक्ष्य न विकम्पितुमर्हसि। धर्माद्धियुद्धश्रेयो अन्यद् क्षत्रियस्य न विद्यते। यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनः क्षत्रियाः पार्थ लभन्ते युद्धमीदृशम्। अथ चेत्त्वमिमं धर्मं संग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि। अकीर्तिं चापि भूतानि कथयिष्यन्ति ते अव्ययां। संभावितस्य चाकीर्तिर्मरणादिर्तिरिच्यते। भयाद्रणादुपरतं मंस्यते त्वां महारथाः।
येषां च बहुमतो भूत्वा यस्य शिलाघवम् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः निन्दन्तंस्तव सामर्थ्यं ततो दुःखतरं नु किं हतो वा प्राप्स्यसि स्वर्गं जित्वा वा भोक्ष्यसे महीम् तस्माद् उत्तिष्ठ कौन्तेय युद्धाय कृतनिश्चयः सुख दुःख समय कृत्वा लाभालाभो जया जयो ततो युद्धाय युज्यस्व नैवं पापमवाप्स्यसि एषा ते अभिहिता सांख्ये बुद्धिर्योगे मां शृणु बुद्ध्या युक्तो यया पार्थ कर्मबन्धं प्रहास्यसि न्याभिमनु कर्ममनासो अस्ति प्रत्यवायो न विद्यते स्वल्पमस्य धर्मस्य त्रायतो महतो भयात् व्यवसायात्मिका बुद्धिरेक कुरु नन्दन बहुशाखह्यनन्ताश्च बुद्धयो अव्यवसायिनां यामिमां पुष्पितां वाचं प्रविदन्ति अविपश्चितः वेदवादरतः पार्थ नान्यद् अस्ति इति वादिनः कामात्मनः स्वर्गपरा जन्म कर्म फलप्रदां क्रिया विशेष बहुलां भोगेश्वर्यगतिं प्रति भोगेश्वर्य प्रसक्तानां तयापहृतचेतसां व्यवसायात्मिका बुद्धिः समाधौ न विधीयते त्रिगुण्य विषया वेता निस्त्रिगुण्य भवार्जुन निर्द्वन्द्व नित्यसत्त्वस्थो निर्जुगक्षेमात्मवान् यावान् अर्थ उदापाने सर्वतः संप्लुतोदके तावान् सर्वेषु वेदेषु ब्राह्मणस्य विजानतः कर्मण्यव्याधिकरस्ते मा फलेषु कदाचन मा कर्मफलहेतुर्मा स्ते संगस्त्वकर्मणि युगस्थः कुरु कर्माणि संगं त्यक्त्वा धनञ्जय सिद्ध्या सिद्ध्यौ समभूत्वा समत्वं युग उच्यते दुरिण शिवरं कर्म बुद्धियोगा धनञ्जय बुद्धौ शरणमन्विंच कृपणः फलहेतवः बुद्धियुक्तो जहातिह उभे सुकृतदुष्कृते तस्माद् योगाय युज्यस्व योगः कर्मसु कौशलं कर्मजं बुद्धियुक्ता हि फलं त्यक्त्वा मनीषिणः जन्मबन्धविनिर्मुक्ता पदं गच्छन्ति अनामयम् यदा ते मोहकलिलं बुद्धिर्व्यतितरिष्यते तदा गन्तासि निर्वेदं श्रोतव्यस्य श्रुतस्य च श्रुतिविप्रतिपन्ना ते यदा स्थास्यति निश्चला समाधावचला बुद्धि सदा योगमवाप्स्यसि अर्जुन उवाच स्थितप्रज्ञस्य का भाषा समाधितस्य केशव समास्थितधिः किं प्रभासेत किमासीत व्रजेत किं श्रीभगवानुवाच प्रजहाति यदा कामान् सर्वान् पार्थमनोगतान् आत्मनैवात्मना तुष्टः स्थितप्रज्ञस्तदोच्यते दुःखेष्वनुद्विग्नः सुखेषु विगतस्वहं वीतरागभयक्रोधः स्थितधीर्मुनिरुच्यते यः सर्वत्रानविस्नेहः तत्तत्प्राप्य शुभाशुभं नाभिनन्दन्ति न द्वेष्टे तस्य प्रज्ञा प्रतिष्ठिता यदा संहरते चायं कुर्मङ्गानिव सर्वशः इन्द्रियाणि इन्द्रिय अर्थेभ्यः तस्य प्रज्ञा प्रतिष्ठिता विषया विनिवर्तन्ते निराहारस्य देहिनः रसोवर्जं रसोऽप्यस्य परं दृष्ट्वा निवर्तते यततो ह्यापि कौन्तेय पुरुषस्य पश्चितः इन्द्रियाणि प्रमाथीनि हरन्ते प्रसभं मनः तानि सर्वाणि संयम्य युक्त आसीत मत्परः वशे हि यस्येन्द्रियाणि तस्य प्रज्ञा प्रतिष्ठिता ध्यायतो विषयान् पुंसः संगस्ते सुपजायते संगात् संजायते कामः कामात् क्रोधो अभिजायते क्रोधाद् भवति सम्मोहः सम्मोहात् स्मृतिविभ्रमः स्मृतिभ्रंशात् बुद्धिनाशो बुद्धिनाशात् प्रणश्यते रागद्वेषवियुक्तेस्तु विषयान् इन्द्रियैश्चरन् आत्मवशेर्विधेयात्मा प्रसादम् अधिगच्छते प्रसादे सर्वदुःखानां हानिरस्योपजायते प्रसन्नचेतसो ह्यासो बुद्धिः पर्यवतिष्ठते नास्ति बुद्धिरयुक्तस्य न चायुक्तस्य भावना न चाभावयतः शान्तिरशान्तस्य कुतः सुखम् इन्द्रियाणां हि चरतां यत् मनो अनुविधीयते तदस्य हरति प्रज्ञां वायुर्नावैवाम्भसि तस्मात् यस्य महाबाहो निगृहीतानि सर्वशः इन्द्रियाणि इन्द्रिय अर्थेभ्यः
तस्य प्रज्ञा प्रतिष्ठिता या निशा सर्वभूतानां तस्यां जागर्ति संयमे यस्यां जागृति भूतानि सा निशा पश्यतो मुनेः आपूर्ण्यमानम् अचिल प्रतिष्ठं समुद्रमापः प्रविशन्ति यद्वद् तद्वद् कामायं प्रविशन्ति सर्वे स शान्तिमाप्नोति न कामकामी विहाय कामन्यः सर्वान् पुमांश्चरति निःस्पृह निर्ममो निरहङ्कारः स शान्तिमधिगच्छति एषा ब्राह्मी स्थिति पार्थ नैनां प्राप्य विमुह्यते स्थित्वा स्यामन्तकालेऽपि ब्रह्मनिर्वाणमुच्यते। ओम तत्सत् श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे सांख्ययोग नाम द्वितीय अध्यायः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। अथ तृतीयोऽध्यायः। अर्जुन उवाच जायसी चित्कर्मणस्ते मता बुद्धिर्जनार्दन तत्किं कर्माणि घोरे मां नियोजयसि केशव व्यामिश्रणिव वाक्येन बुद्धिं मोहयसि मे तदेकं वद निश्चित्य येन श्रेयमाप्नुयाम। श्रीभगवानुवाच लोके अस्मिन् द्विविधा निष्ठा पुरा प्रोक्ता मया नघ ज्ञानयोगेन सांख्यानां कर्मयोगेन योगिनां न कर्मणामनारम्भा नैष्कर्म्यं पुरुषोऽश्नुते न च संन्यासनादेव सिद्धिं समधिगच्छति न हि कश्चित् क्षणमपि जातु तिष्ठत्य कर्मकृद् कार्यसे ह्यवशः कर्म सर्वः प्रकृतिजैर्गुणैः कर्मेन्द्रियाणि संयम्य यस्ते मनसा स्मरन् इन्द्रियार्थान् विमूढात्मा मिथ्याचारः स उच्यते। यस्त्विन्द्रियाणि मनसा नियम्य भरतेर्जुन कर्मेन्द्रियैः कर्मयोगमसक्तः स विशिष्यते। नियतं कुरु कर्म त्वं कर्म ज्याह्वय कर्मणः शरीरयात्रापि च ते न प्रसिद्ध्येत कर्मणः यज्ञार्थात् कर्मणो अन्यत्र लोकोऽयं कर्मबन्धनः तदर्थं कर्म कौन्तेय मुक्तसङ्गः समाचर। सह यज्ञः प्रजा सृष्ट्वा पुरोवाच प्रजापतिः अनेन प्रसविद्यस्विष्यध्वम् एषवो अष्टिष्वकामधृक् देवान् भावयतानेन ते देवा भावयन्तु वः परस्परं भावयन्तः श्रेयः परमवाप्स्यथ। इष्टान् भोगान् हि वो देवा दास्यन्ते यज्ञभावितः तेदर्थान् प्रदायेभ्यो यो भुङ्क्तेस्तेन एव स। यज्ञशिष्टाशिनः सन्तो मुच्यन्ते सर्वकिल्बिषैः भुञ्जते ते तदहं पापा ये पञ्चन्ति आत्मकारणात् अन्नाद् भवनि भूतानि पर्जन्यात् अन्नसम्भवः यज्ञात् भवति पर्जन्यो यज्ञकर्मसमुद्भवः कर्म ब्रह्मोद्भवं विद्धि ब्रह्मक्षरसमुद्भवं तस्मात् सर्वगतं ब्रह्म नित्यं यज्ञे प्रतिष्ठितम् एवं प्रवर्तितं चक्रं नानुवर्तय इति हयः अघायुरिन्द्रिय आराममुघं पार्थ स जीवति यस्त्वात्मरतिरेव स्यादात्मतृप्तश्च मानवः आत्मन्येव च सन्तुष्ट तस्य कार्यं न विद्यते नैव तस्य कृतेनार्थो न कृतेनः कश्चन न चास्य सर्वभूतेषु कश्चित् अर्थविपाश्रयः तस्मादसक्तः सततं कार्यं कर्म समाचर असक्तो ह्याचरन् कर्म परमाप्नोति पुरुषः कर्मण्येव हि संसिद्धिमास्थिता जनकादयः लोकसङ्ग्रहमेवापि संसर्शं कर्तुमर्हसि यद्यद् आचरति श्रेष्ठस्तस्तद् एवैतरो जनः स यत् प्रमाणं कुरुते लोकस्तदनुवर्तते न मे पार्थस्ति कर्तव्यं त्रिषु लोकेषु किंचन नानवाप्तव्यं वर्त एव च कर्मणि यदि हि अहं न वर्तेयं जातु कर्मणि तन्द्रितः मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः उत्सिदयोरिमे लोका न कुर्यां कर्म चेदहं शङ्करस्य च कर्ता स्यामुपहन्यमा प्रजाः सक्तः कर्मण्य विद्वांसो यथा कुर्वन्ति भारत कुर्याद् विद्वान् सदा सक्त चिकीर्षु लोकसंग्रहं न बुद्धिभेदं जनयेद ज्ञानं कर्म संगिनां जो सयेद सर्वकर्माणि विद्वान् युक्तः समाचरन् प्रकृतिः क्रियमाणानि गुणैः कर्माणि सर्वशः
अहंकार विमूढ़ात्मा कर्तारहमिति मन्यते। तत्त्ववित्तु महाबाहो गुणकर्मविभागयोः गुणा गुणेषु वर्तन्त इति मत्वा न सज्जते। प्रकृतिर्गुणसम्मूढाः सज्जन्ते गुणकर्मसु तान् कृत्स्नविदो मन्दात् कृष्णवित् न विचालयेत्। मयि सर्वाणि कर्माणि सन्न्यस्य आध्यात्मचेतसा निराशी निर्ममो भूत्वा युध्यस्व विगतज्वरा। ये मे मतमिदं नित्यमनुतिष्ठन्ति मानवाः श्रद्धावन्तो अनुसूयन्तो मुच्यन्तेत्यपि कर्मभिः। ये त्विदम् अभ्यसूयन्तो नानुतिष्ठन्ति मे मतं सर्वज्ञानविहूढास्तान् विद्धि नष्टान् चेतसः। सदृशं चेष्टसे सस्याः प्रकृतिर्ज्ञानवानपि प्रकृतिं जानति भूतानि निग्रह किं करिष्यति। इन्द्रियस्य अर्थे रागद्वेषौ स्थितौ तयोर्नः वशमागच्छेतो ह्यस्यो परिपन्थिनो। श्रेयान् स्वधर्मविगुणः परधर्मासनुष्ठितात् स्वधर्मे निधनं श्रेयः परधर्मो भयावहम्। अर्जुन उवाच अथ केन प्रयुक्तो अयं पापं चरति पुरुषः अनिच्छन्नपि वाष्णेयः बलादेव नियोजितः। श्रीभगवानुवाच काम एष क्रुधो एष रजो गुणसमुद्भवः महासन महापात्मा विद्धेन इह वैरिणं धूमेन व्रियते बह्निः यथार्दशो मलेन च तथा उल्बेनावृतो गर्भस्तथा तेनमिदम् आवृतं ज्ञानमेतेन ज्ञानिनो नित्यवैरिणा कामरूपेण कौन्तेय दुष्पुरेण नलेन च। इंद्रियाणि मनोबुद्धिरस्याधिष्ठानमुच्यते एतैर्विमोहयत्येष ज्ञानम् आवृत्य देहिनां। तस्मात् तमिन्द्रियाण्यादौ नियम्य भरतर्षभ पात्मानं प्रजहिहेनं ज्ञानविज्ञाननाशनम्। इंद्रियाणि पराण्याहु इन्द्रियेभ्यः परं मनः मनसस्तु परा बुद्धिर्यो बुद्धेः परतस्तु सहम्। एवं बुद्धि परं बुद्ध्वा संस्तभ्य आत्मना जहि शत्रु महाबाहो कामरूपं दुरासदम्। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्मयोगो नाम तृतीयोऽध्यायः। अथ चतुर्थोऽध्याय। श्रीभगवानुवाच इमं विवस्वते योगं प्रोक्तवाहनमव्ययं विवस्वान्मनविप्राह मनुरिक्ष्वकविब्रवीत्। एवं परंपरा प्राप्तम् इमं राजर्षयो विदुः सकाले नेह महता योगो नष्टः परं तपम् स एवाय मयाति अद्य योगः प्रोक्तः पुरातनः भक्तोऽसि मे सखा चेति रहस्यं हि तदुत्तमम्। अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथम एतद्विजानीयां त्वमादौ प्रोक्तवानिति। श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तानि अहं वेद सर्वाणि न त्वं वेत्थ परं तपम्। अजोऽपि सन् अव्ययो आत्मा भूतानामीश्वरोऽपि सन् प्रकृतिस्वमधिष्ठाय सम्भवामि आत्ममाययां। यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम्। परित्राणाय साधूनां विनाशाय च दुष्कृतां धर्म संस्थापनार्थाय सम्भवामि युगे युगे। जन्म कर्म च मे दिव्यम् एवं यो वेत्ति तत्त्वतः त्यक्त्वा देहं पुनर्जन्म नैति मामेति सोऽर्जुन। वितराग भयक्रोधा मन्मया मुपाश्रिताः बहवो ज्ञानतपसा पूता मद्भावमागताः। ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम्। मम वर्त्मानुवर्तन्ते मनुष्याः पार्थ सर्वशः काङ्क्षन्तः कर्मणां विद्धि सिद्धिं भजन्तैः देवताः। क्षिप्रं हि मानुषे लोके सिद्धिर्भवति कर्मजा चातुर्वर्ण्यमया सृष्टं गुणकर्मविभागशः तस्य कर्तारमपि मां विद्धिर्कर्तारमव्ययम्। न मां कर्माणि लिम्पन्ति न मे कर्मफलेष्वः इति मां यो अभिजानाति कर्मभिर्न स बध्यते। एवं ज्ञात्वा कृतं कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वैः पूर्वतरं कृतं। किं कर्मेति कवयो अव्यत्र विमोहितः तत्ते कर्म प्रवक्ष्यामि यद् ज्ञात्वा मोक्ष्यसि अशुभात्। कर्मणो ह्यपि बोद्धव्यं च विकर्मणः अकर्मणश्च बोद्धव्यं गहना कर्मणो गतिः। कर्मण्यः कर्म यः पश्येद कर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत्। यस्य सर्वे समारम्भाः कामसङ्कल्पवर्जिताः ज्ञानाग्निदग्धकर्माणं तमाहुः पण्डितं बुधाः।
त्यक्त्वा कर्मफलासंगम नित्यतृप्तनिराश्रयः कर्मण्यप्रवृत्तोऽपि नैव किंचित् करोति सः निराशीर्यत चित्तात्मा त्यक्त सर्वपरिग्रह शारीरं केवलं कर्म कुर्वन् आप्नोति किल्बिषं यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः शमः सिद्धवसिद्धौ च कृत्वापि न निबध्यते गतसङ्गस्य मुक्तस्य ज्ञानावस्थितचेतसः यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्मं हवि ब्रह्माग्नो ब्रह्मणाहुतां ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिनां देवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माग्नावपरे यज्ञं यज्ञनेवोपजुहते श्रोत्रादीन इंद्रियाण्यन्ये संयमाग्निषु जुहते शब्दादीन विषयान्यन्य इंद्रियाग्निषु जुहते सर्वाणि इंद्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम योगाग्नो जुहते ज्ञानदीपिते द्रव्ययज्ञ ज्ञान यज्ञस्तपो यज्ञ तथा परे स्वाध्याय ज्ञान यज्ञाश्च यतः संसितव्रताः अपान जुहति प्राणं प्राणपानं तथा परे प्राणापानगतिरुद्ध्वा प्राणायामपरायणाः अपरे नियताहारा प्राणान् प्राणेषु जुहते सर्वे अप्यति यज्ञवेदो यज्ञक्षपितकल्मषः यज्ञशिष्टामृतभोजो यान्ति ब्रह्म सनातनं नायं लोको अस्त्यज्ञ कृतो अन्यः कुरु सत्तमम् एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विद्धितान् सर्वान् एवं ज्ञातविवक्ष्यसे सृजान् द्रव्यमया यज्ञात् ज्ञानयज्ञः परं तप सर्वं कर्मखिलं प्रार्थ ज्ञाने परिसमाप्यते तद्विद्धि प्रणिपातेन परिप्रश्नेन सेवया उपदिक्ष्यन्ति ते ज्ञानं ज्ञानिनां तत्त्वदर्शिनां यद् ज्ञात्वा च पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतान्यशेषेण द्रक्ष्यस्य आत्मन्यथो मयि अपि चेदसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथेधांसि समिद्धो अग्निर्भस्मसात् कुरुते ऋजुन ज्ञानाद्ग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दते श्रद्धावां लभते ज्ञानं तत्परः संयतेन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेण अधिगच्छति यज्ञश्च श्रद्धानश्च संशय आत्मा विनश्यति नायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगसन्न्यस्तकर्माणः ज्ञानसंच्छिन्न संशयम् आत्मवन्तं च कर्माणि निबध्नन्ति धनञ्जयम् तस्माद् ज्ञानमसम्भूतं हृत्तं ज्ञानसिनात्मनः चित्रेणं संशयं योगमुत्तिष्ठोत्तिष्ठ भारत ओम तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे ज्ञानकर्म संन्यास योगो नाम चतुर्थोऽध्यायः अथ पंचमोऽध्यायः अर्जुन उवाच संन्यासं कर्मणां कृष्ण पुनर्योगं च शंससि यत्श्रेयहितयोरेकं तन्मे ब्रूहि सुनिश्चितं श्रीभगवानुवाच संन्यासः कर्मयोगश्च निःश्रेयसकराबुभौ तयोस्तु कर्मसन्न्यासात् कर्मयोगविशिष्यते ज्ञेयः स नित्यसन्न्यासी यो न द्वेष्टि न काङ्क्षति निर्द्वन्द्वो हि महाबाहो सुखं बन्धात् प्रमुच्यते सांख्य योग पृथग्बालाः प्रवदन्ति न पंडिताः एकमप्यास्थितः सम्यक् उभयोर्विन्दते फलं यत् सांख्ये प्राप्यते स्थानं तद् योगैरपि गम्यते एकं सांख्यं च योगं च यः पश्यति स पश्यति संन्यासस्तु महाबाहो दुःखम् आप्तुमयो गतः योगयुक्तो मुनिर्ब्रह्म नाचिरेण अधिगच्छति। योगयुक्तो विशुद्धात्मा विजितात्मा जितेन्द्रियः सर्वभूतात्मभूतात्मा कुर्वन्नपि न लिप्यते नैव किंचित् करोमीति युक्तो मन्येत तत्त्वविद् पश्यन् शृण्वन् सुसन् जिघ्नन् अश्नन् गच्छन् स्वपन् शशन् प्रलपन् विसृजन् गुणस्मिन् उन्मिषन् निमिषन् अपि इन्द्रियाणि इन्द्रियार्थेषु वर्तन्त इति धारयन् ब्राह्मण्यधाय कर्माणि संगं त्यक्त्वा करोति यः लिप्यते न स पापेन पद्मपत्रैवाम्भसां
कायेन मनसा बुद्ध्या केवलैरिन्द्रियैरपि योगिनः कर्म कुर्वन्ति संगं त्यक्त्वा आत्मशुद्धये युक्तः कर्मफलं त्यक्त्वा शान्तिमाप्नोति नैष्टिकीम् अयुक्तः कामकारेण फले सक्तो निबध्यते सर्वकर्माणि मनसा सन्न्यस्यास्ते सुखं वशे नवद्वारे पुरे देहि नैव कुर्वन्न कारयन् न कर्तृत्वं न कर्माणि लोकस्य सृजति प्रभुः न कर्मफलसंयोगं स्वभावस्तु प्रवर्तते नादत्ते कस्यचित् पापं न चैव सुकृतं विभुः अज्ञानेनावृतं ज्ञानं तेन मुह्यन्ति जन्तवः ज्ञानेन तु तदज्ञानं येषां नाशितमात्मनः तेषामादित्यवत् ज्ञानं प्रकाशयति तत्परं तद्बुद्धिस्तदात्मा तद्निष्ठा तत्परायणाः गच्छन्त्य पुनरावृत्तिं ज्ञाननिर्धूतकल्मषाः विद्याविनयसम्पन्ने ब्राह्मणे गविहस्तिने शनि चैव सपाके च पण्डितः समदर्शिनः इहैव तैर्जितः स्वर्गो येषां साम्यस्थितं मनः निर्दोषामि समं भूत् ब्रह्म तस्मात् ब्रह्मणि ते स्थितां न प्रहुष्यत प्रियं प्राप्यं न द्विजित प्राप्य च प्रियं स्थिरबुद्धिरसम्मूढो ब्रह्मविद् ब्रह्मणि स्थितः बाह्य सर्वेषु शक्तात्मा विन्दति आत्मनि यत् सुखं स ब्रह्मयुगयुक्तात्मा सुखम अक्षयमश्नुते। ये ही संस्पर्शजा भोगा दुख यो नज एवते आद्यन्तवन्तः कौन्तेय नेतेषु रमते बुधाः शक्नोति यैव यः सोढुं प्राक् शरीरभक्षणात् कामक्रोधोद्भवं वेगं स युक्तः स सुखी नरः यो अन्तः सुखन्तः आरामस्तथान्तः ज्योतिरेव यः स योगी ब्रह्मनिर्वाणं ब्रह्मभूतो अधिगच्छति लभन्ते ब्रह्मनिर्वाणं ऋषयः क्षीणकल्मषः छिन्नद्वैधजितात्मानः सर्वभूतहिते रताः। बोल बोल क्या जो तुला धीरे धीरे भाई उनको बोलो बात ना करे प्लीज। बोल के आओ अंदर से बोल के आओ। काम क्रोध वियुक्तानां यतिनां यत चेतसाम अभितो ब्रह्म निर्वाणं वर्तते विदितात्मनां स्पर्शान् कृत्वा बहिर्बाह्यां चक्षुचैवान्तरे भ्रुवोः प्राणापानो समकृत्वा नासाभ्यन्तरचारिणौ यतीन्द्रियमनोबुद्धिर्मुनिर्मोक्षपरायणः विगते च भयक्रोधो यः सदा मुक्त एव स भोक्तारं यज्ञतपसां सर्वलोकमहेश्वरं सुहृदं सर्वभूतानां ज्ञात्वा मां शान्तिमृच्छति। ओम तत्सदिति श्रीमद्भगवद्गीतासु ब्रह्म विद्यां योगशास्त्रे श्रीकृष्णार्जुन संवादे कर्म संन्यास योगो नाम पंचमोऽध्यायः अथ षष्ठोऽध्याय श्री भगवानुवाच अनाश्रितः कर्मफलं कार्यं कर्म करोति यः स सन्न्यासी योगी च न निरग्नि न चाक्रियः यं सन्न्यासमिति प्राहुर्योगं तं विद्धि पाण्डव न ह्यसन्न्यास संकल्प योगी भवति कश्चन आरुरुक्षमुनिर्योगं कर्म कारणमुच्यते योगारूढस्तस्यैव शमः कारणमुच्यते यदा हीनेन्द्रियार्थेषु न कर्मसु अनुसज्जते सर्वसंकल्पसंन्यासी योगारूढस्तदुच्यते उद्धरेदात्मना आत्मना नात्मना वसादयेत् आत्मैव ह्यात्मनो बुद्धि आत्मैव रिपु आत्मनः बन्धुरात्मात्मनस्तस्य येनात्मा आत्मना जितः अनात्मनस्तु शत्रुत्वे वर्तेत आत्मनि शत्रुवद् जितात्मनः प्रशान्तस्य परमात्मा समाहितः शीतोष्ण सुख दुःखेषु यथा मानपमानयोः ज्ञान विज्ञान तृप्तात्मा कुटस्थो विजितेन्द्रियः युक्त इत्युच्यते योगी समलुष्ट्रास्मकाञ्चनः सुहृत् मित्र अरिउदासीन मध्यस्थ द्वेषु बन्धुषु साधुष्वपि च पापेषु समर्बुद्धिर्विशिष्यते योगी युञ्जित सततम् आत्मानं रहसि स्थितः
एकाकी जतचित्तात्मा निराशीर परिग्रहं शुचोदिश प्रतिष्ठाप्य स्थिरमानसमात्मनः नात्युश्रितं नातिनीचं चलाजीन कुशोत्तरं तत्रेखाग्रं मनः कृत्वा यतचित्तेन्द्रियक्रियः उपविश्यासने युञ्ज्याद् योगमात्मविशुद्धये समं कायशिरोग्रीवं धारयन् चलं स्थितः सम्प्रेक्ष्य नासिकाग्रं स्वं देशांश्चावनवलोकयन् प्रशान्तात्मविगतभिर्ब्रह्मचारी प्रतिष्ठितः मनः संयम्य मच्चित्तो युक्त आसीत् मत्परं युञ्जन् एवं सदात्मानं योगे नियतमानसः शान्तिं निर्वाणं परमां मत्संस्थामधिगच्छति नाति अस्नतस्तु योगोऽस्ति न चैकान्तमनस्नतः न चाति स्वप्नशीलस्य जाग्रतो नैव चार्जुनं युक्ताहार विहारस्य युक्तचेष्टस्य कर्मसु युक्तस्वप्नावबोधस्य योगो भवति दुःखहां यदा विनियतं चित्तम् आत्मनेव अवतिष्ठते निष्पः सर्वकामेभ्यो युक्त इत्युच्यते तदा यथादिपरिवातस्थो नेङ्गते समपास्मता योगिनो जतचित्तस्य युञ्जतो योगमात्मनः यत्रो परमते चित्तं निरुद्धं योगसेवयां यत्र चैवात्मनात्मनं पश्यन् नात्मनि तुष्यति सुखमात्यन्तिकं दत्तं बुद्धिग्रामम् अतन्द्रियं वेत्ति यत्र न चैवायं स्थितश्चलितमान तत्त्वतः यं लब्ध्वा च परं लाभं मन्यते नाधिकं ततः यस्मिन् स्थितो न दुःखेन गुरुणापि विचल्यते तं विद्या दुःख संयोग वियोगम योग संगीतम सनिश्चयेन योक्तव्य योगो अनिर्वण चेतसां संकल्प प्रभवान कामं त्यक्त्वा सर्वान् शेषतः मनसेवेन्द्रिय ग्रामं विनियम्य समन्ततः शनैः शनैरुपयमे बुद्ध्या धृति गृहीतयाम् आत्मसंस्तमनः कृत्वा न किंचित् अपि चिन्तयेत् यतो यतो निश्चरति मनश्चञ्चलमस्थिरं ततस्ततो नियमैस्तद् आत्मनैव वशं नयेत् प्रशान्तं मनसः ह्येनं योगिनं सुखमुत्तमम् उपेति शान्तरजसं ब्रह्मभूतमकल्मषं युञ्जन् एवं सदात्मानं योगी विगतकल्मषः सुखेन ब्रह्म संस्पर्शमत्यन्तं सुखमश्नुते सर्वभूतस्थमात्मानं सर्वभूतानि चात्मनि इक्षते योगयुक्तात्मा सर्वत्र समदर्शनः यो मां पश्यति सर्वत्र सर्वं च मयि पश्यति तस्याहं न प्रणश्यामि स च न मे प्रणश्यति सर्वभूतस्थितं यो मां भजत्येकमस्थितः सर्वथा वर्तमानोऽपि स योगी मयि वर्तते आत्मोपम्येन सर्वत्र समं पश्यति यो अर्जुनं सुखं वा यदि वा दुःखं स योगी परमं मतः अर्जुन उवाच यो अयं योगस्त्वया प्रोक्तः सम्येन मधुसूदनम् एतस्याहं न पश्यामि चञ्चलत्वं स्थितिं स्थिरां चञ्चलं हि मनः कृष्ण प्रमाथि बलवदृढं तस्याहं निग्रहं मन्ये वायुरिव सुदुष्करं श्रीभगवानुवाच असंशयं महाबाहो मनो दुर्निग्रहं चलम् अभ्यासेन तु कौन्तेय वैराग्येण च गृह्यते असंजत आत्मना योगो दुष्प्राप्य इति मे मतिः वश्यात्मना तु यो तथा शक्यो अवाप्तुमुपायतः अर्जुन उवाच अयतिः श्रद्धयोपेतो योगाश्चलितमानसः अप्राप्य योगसंसिद्धिं कां गतिं कृष्णं गच्छति कश्चित् नौभयविभ्रष्ट छिन्ना भ्रमिव नश्यति अप्रतिष्ठो महाबाहो विमूढो ब्राह्मणः पथि एतत् मे संशयं कृष्ण छेत्तुम् अर्हसि अशेषतः तदन्यः संशयस्यास्य छेत्ता न ह्युपपद्यते श्रीभगवानुवाच पार्थ नैवेहनामुत्र विनाशस्तस्य विद्यते न हि कल्याणकृत् कश्चित् दुर्गतिं तात गच्छति प्राप्य पुण्यकृतं लोकानुसित्वा शाश्वतिः समाहां शुचिनां श्रीमतां गेहे योगभ्रष्टो अभिजायते अथवा योगिनामेव कुले भवति धीमताम् एतद्धि दुर्लभतरं लोके जन्म यदीदृशं
तत्र तं बुद्धिसंयोगं लभते पौर्वदेहिकं यतते तच्चतो भूयः संसिद्धौ कुरु नन्दनां पूर्वाभ्यासेनैव तेनैव ह्रियते ह्यवसु अपि सह जिज्ञासुरपि योगस्य शब्दब्रह्माति वर्तते प्रयत्नाद्यतमानस्तु योगी संशोध्य किल विषः अनेक जन्म संसिद्धिस्ततो याति परां गतिं तपस्विभ्यो अधिको योगी ज्ञानभ्योऽप्यमतोऽधिकः कर्मिभ्यश्चाधिको योगी तस्मात् योगी भवार्जुना योगिनामपि सर्वेषां मद्गतेन अन्तरात्मनां श्रद्धावान् भजते यो मां समयुक्ततमो मतः। ओम तत्सदि श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्म विद्यां योगशास्त्रे श्रीकृष्णार्जुन संवादे आत्मसंयम योगो नाम षष्ठो अध्यायः अथ सप्तमोऽध्याय। श्रीभगवानुवाच मय्यासक्तमनः पार्थ योगं युञ्जन्मदाश्रयः असंशयं समग्रं मां यथा यास्यसि तत्शृणु ज्ञानं ते अहं सविज्ञानमिदं वक्ष्यामि अशेषतः यज्ञात्वा निह भूयो अन्यद् ज्ञातव्यम् अवशिष्यते मनुष्याणां सहस्रेषु कश्चित् यतति सिद्धये यततामपि सिद्धानां कश्चित् मां वेत्ति तत्त्वतः भूमिरापवनरुवायुखं मनोबुद्धिरेव च अहङ्कारमिति यं मे भिन्ना प्रकृति अष्टधा अपरेयमितं स्तन्यां प्रकृतिं विद्धि मे परां जीवभूतां महाबाहो योजितं धार्यते जगत् एतज्जोनिनि भूतानि सर्वाणि इति उपधारय अहं कृष्णस्य जगतः प्रभवः प्रलयस्तथा मत्तः परतरं नान्यत् किञ्चित् अस्ति धनञ्जय मयि सर्वमिदं प्रोतं सूत्रे मणिगणा इव रसोऽहमप्सु कौन्तेय प्रभास्मि शशिसूर्ययोः प्रणवः सर्ववेदेषु शब्दः खे परुषं नृषु पुण्यो गन्धपृथिव्यां च तेजश्चास्मि भावसौ जीवनं सर्वभूतेषु तपश्चास्मि तपस्विषु बीजं मां सर्वभूतानां विद्धि पार्थ सनातनं बुद्धिमतामस्मि तेजस्तेजस्विनामहं बलं बलवतां चाहं कामरागविवर्जितं धर्माद् विरुद्धभूतेषु कामोऽस्मि भरतर्षभं ये चैव सात्विका भावा राजसास्तमसाश्च ये मत्तः एवेति तान् विद्धि न त्वहं तेषु ते मयि त्रिभिर्गुणैर्मयिर्भावैर्यभिः सर्वमिदं जगत् मोहितं नाभिजानेति मामेभ्यः परमव्ययं देवी हि सगुणमयि मम माया दुरत्ययां मामेव ये प्रपद्यन्ते मायाम् एतां तरन्ति ते न मां दुष्कृतिनो मूढाः प्रपद्यन्ते नराधमाः माययापहृतज्ञानासुरं भावमाश्रिताः चतुर्विधा भजन्ते मां जनाः सुकृतिनोऽर्जुनम् आर्तो जिज्ञासु अर्थार्थी ज्ञानतः भरतर्षभः तेषां ज्ञाने नित्ययुक्तो एकभक्तिर्विशिष्यते प्रियो हि ज्ञानिनो अत्यर्थम् अहं स च मम प्रियः उदारः सर्व एवेति ज्ञानी त्वात्मैव मे मतम् आस्थितः स हि युक्तात्मा मावेवानुत्तमां गतिं बहूनां जन्मनामन्ते ज्ञानवान् मां प्रपद्यते वासुदेवः सर्वमिति स महात्मा सुदुर्लभं कामैस्तैस्तिहृतज्ञानाः प्रपद्यन्ते अन्यदेवतः तं नियममास्थाय प्रकृत्या नियतः स्वयं यो यां तनुं भक्तः श्रद्धयार्चितुमुच्यते तस्या चलां श्रद्धां तामेव विदधाम्यहम् सतया श्रद्धया युक्त तस्या आराधनम् ईहते लभते च ततः कामान् मयैव विहितान् हितान् अन्तबन्तु फलं तेषां तद्भवति अल्पमेधसां देवान् देवजयो यान्ति मद्भक्ता यान्ति मामपि अव्यक्तं व्यक्तिमापन्नः मन्यन्ते मम बुद्धयः परं भावमजानन्तो ममाव्ययमनुत्तमं नाहं प्रकाशः सर्वस्य योगमाया समावृतः मूढो अयं नाभिजानाति लोकमाम् अजमव्ययं वेदाहं समतीतानि वर्तमानानि चार्जुन भविष्यानि च भूतानि मां तु वेदश्च न कश्चन इच्छाद्वेषसमुत्थेन द्वन्द्वमोहेन भारत सर्वभूतानि समूहं सर्गे यान्ति परं तपं
येषां त्वन्तगतं पापं जनानां पुण्यकर्मणां त्वे द्वन्द्वमोहनिर्मुक्ता भजन्ते मां दृढव्रतां जरामरणमोक्षाय मामाश्रित्य यतन्ति ये ते ब्रह्म तद्विदुः कृष्णम् आध्यात्मं कर्म चाखिलं साधिभूतादिदैवं मां साधियज्ञं च ये विदुः प्रयाणकाले अपि च मां ते विदुर्युक्तचेतसः। ओम तत्सदि श्रीमद्भगवद्गीतासु ब्रह्म विद्यां योगशास्त्रे श्री कृष्णार्जुन संवादे ज्ञान विज्ञान योग नाम सप्तमोऽध्यायः अथ अष्टमोऽध्याय। अर्जुन उवाच किं तद् ब्रह्म किमाध्यात्मं किं कर्म पुरुषोत्तमम् आधिभूतं च किं प्रोक्तम् आधिदैवं किमुच्यते आधियज्ञः कथं को अत्र देहे अस्मिन् मधुसूदनं प्रयाणकाले च कथं ज्ञेयो असेन्यतात्मभिः। श्रीभगवानुवाच अक्षरं ब्रह्म परमं स्वभावाध्यात्ममुच्यते भूतभावभवत्करो विसर्गः कर्मसंज्ञितः आधिभूतं क्षरोभावः पुरुषश्चाधिदैवतम् आधियोग्यमहम् एवात्र देहे देहभृताम्बरम् अंतकाले च मामेव स्मरन् उक्त्वा कलेवरं यः प्रयाति समद्भावं याति नास्त्यन्त्र संशयः यं यं वापि स्मरन् भावं त्यजत्यन्ते कलेवरं तं तमेवेति कौन्तेय सदा तद्भावभावितः। तस्मात् सर्वेषु कालेषु मामनुस्मर युज्य च मयि अर्पितमनो बुद्धिर्मामेवेश्यस्य संशयम् अभ्यासयोगयुक्तेन चेतसा नन्यगामिना परमं पुरुषं दिव्यं याति पार्थानुचिन्तयन्। कविं पुराणम् अनुशासितारं मनोरणीयां स्मनुस्वरेद्यः सर्वस्य धातारमचिन्त्य रूपम् आदित्यवर्णं तमसः परस्ताद् प्रयाणकाले मनसा चलेन भक्त्या युक्तो योगबलेन चैव भुवोर्मध्ये प्राणमावेश्य सम्यग् शतं परं पुरुषमुपेति दिव्यं यदक्षरं वेदविदो वदन्ति विशन्ति यद्जतयो वीतरागां यदिच्छन्तो ब्रह्मचर्यं चरन्ति तत्ते पदं संग्रहेण प्रवक्ष्ये। सर्वद्वाराणि संयम्य मनोवृत्तिनिरुध्य च मूर्ध्यात्मनः प्राणम् आस्थितो जगधारणाम् ओमिति अक्षरं ब्रह्म व्यहरन् ममनुस्मरन् यः प्रयाति तजन् देहं स याति परमां गतिम् अनन्यचेतः सततं यो मां स्मरति नित्यशः तस्याहं सुलभः पार्थ नित्ययुक्तस्य योगिनः मामपेत्य पुनर्जन्म दुःखालयं शाश्वतं नाप्नुवन्ति महात्मानः संसिद्धिं परमां गताम् आब्रह्मभुवनाद् लोकाः पुनरावर्तिनोऽर्जुन मामुपेत्य तु कौन्तेय पुनर्जन्म न विद्यते सहस्रयुगपर्यन्तमर्हयत् ब्रह्मणे विदुः रात्रिं युगसहस्रान्तां ते अहोरात्रविदो जनाः अव्यक्ताद्व्यक्तयः सर्वाः प्रभवन्ति रहो आगमे रात्रागमे प्रलीयन्ते तत्रैव अव्यक्तसंज्ञके भूतग्रामः सेवायं भूत्वा भूत्वा प्रलीयते रात्रागमे अवसः पार्थ प्रभवति आगमे तस्मात् परतस्मास्तु भावो अन्यो अव्यक्तो अव्यक्ता सनातनः यः स सर्वेषु भूतेषु नश्यसो न विनश्यति अव्यक्तोऽक्षर इत्युक्तं स्तमाहो परमां गतिं यं प्राप्य न निवर्तन्ते तद्धाम परमं मम पुरुषः स परः पार्थ भक्त्या लभ्यस्तनन्ययां यस्यान्तः स्थाने भूतानि येन सर्वमिदं ततं यत्र कालतनावृत्तिमावृत्तिं चैव योगिनः प्रयाता यान्ति तं कालं वक्ष्यामि भरतर्षभम् अग्निर्ज्योतिरः शुक्लषण्मासा उत्तरायणं तत्र प्रयाता गच्छन्ति ब्रह्मविदो जनाः धूमरात्रिस्थिता कृष्णः षण्मासा दक्षिणायनं तत्र चान्द्रमसं ज्योतिर्योगे प्राप्य निवर्तन्ते शुक्लकृष्णगतिर्हेषे जगतः शाश्वते मते एकया यात्यनावृत्तिम्
अन्यया अतिवर्तते पुनः नैते सोते पार्थजानन् योगी मुह्यति कश्चन तस्मात् सर्वेषु कालेषु योगयुक्तो भवार्जुन वेदेषु यज्ञेषु तपःसु चैव दानेषु यत्पुण्यफलं प्रदिष्टम् अत्येति तत्सर्वमिदं विदित्वा योगिं परं स्थानमुपेति चाद्यम्। ओम तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे अक्षर ब्रह्मयोगो नाम नवमो अष्टमो अध्यायः। अथ नवमो अध्याय श्रीभगवानुवाच कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। श्रीभगवानुवाच इदं तु ते गुह्यतमं प्रवक्ष्यामि अनसूयवे ज्ञानं विज्ञानसहितं यद्ज्ञात्वा मोक्ष्यसे अशुभात् राजविद्या राजगुह्यं पवित्रम् इदमुत्तमं प्रत्यक्षावगमं धर्म्यं सुसुखं कर्तुमव्ययम् अश्रद्धधानः पुरुषा धर्मस्यास परन्तप अप्राप्यं मां निवर्तन्ते मृत्यु संसारवर्त्मनि मया ततमिदं सर्वं जगद् अव्यक्तमूर्तिनां मत्थानि सर्वभूतानि न चाहं तेषु अवस्थितः न च मत्थानि भूतानि पश्य मे युगमैश्वरं भूतभृत् न च भूतस्थो ममात्मा भूतभावनः यथाकाशस्थितो नित्यं वायुः सर्वत्र गो महान् तथा सर्वाणि भूतानि मत्थानि इति उपधारयम् सर्वभूतानि कौन्तेय प्रकृतिं जानति मामिकां कल्पक्षये पुनस्तानि कल्पादौ विसृजाम्यहं प्रकृतिं स्वमद अवष्टभ्य विसृजामि पुनः पुनः भूतग्राममिमं कृत्स्नम् अवसं प्रकृतेर्वशाद् न च मां तानि कर्माणि निबध्नन्ति धनञ्जय उदासीनवदासीनम् असक्तं तेषु कर्मसु मयि अध्यक्षेण प्रकृतिः सूयते सचराचरं हेतुनानेन कौन्तेय जगद्विपरिवर्तते अवजानन्ति मां मूढा मानुषीं तनुमाश्रितं परं भावं जानन्तो मम भूतमहेश्वरम् मोघासा मोघकर्माणो मोघज्ञानविचेतसः राक्षसीम् आसुरीं चैव प्रकृतिं मोहिनीं श्रिताः महात्मानस्तु मां पार्थ देवीं प्रकृतिम् आश्रिताः भजन्त्यनन्यमनसो ज्ञात्वा भूतादिमव्ययम् सततं कीर्तयन्तो मां यतन्तश्च दृढव्रताः नमस्यन्तश्च मां भक्त्या नित्ययुक्ता उपासते ज्ञानयज्ञेन चाप्यन्ये यजन्तो मामुपासते एकत्वेन पृथक्त्वेन बहुधा विश्वतो मुखम् अहं क्रतुरहं यज्ञः स्वधामम् अहम् औषधं मन्त्रो अहम् एवाज्यम् अहम् अग्निरहं हुतं पिता अहमस्य जगतो माता धाता पितामहं वेद्यं पवित्रम् ओंकारं रुक्षाम यजुरेव च गतिर्भर्ता प्रभुः साक्षी निवासः शरणं सुहृद् प्रभवः प्रलयः स्थानं निधानं बीजमव्ययं तपामि अहं वर्षं निगृह्णामि उत्सृजामि च अमृतं चैव मृत्युश्च सदसच्च अहम् अर्जुनं त्रिविद्यमां सोमपापूतपापा यज्ञैरिष्ट्वा स्वर्गतिं प्रार्थयन्ते ते पुण्यमासाद्य सुरेन्द्रलोकम् अश्नन्ति देव्यन्दिनि देवभोगाम् ते तं भुक्त्वा स्वर्गलोकं विशालं क्षिणे पुण्ये मर्त्यलोकं विशन्ति एवं त्रैधर्मम् अनुप्रपन्ना गतागतं कामकामा लभन्ते अनन्यश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्यभियुक्तानां योगक्षेमं वहाम्यहम् ये अप्यन्यदेवता भक्ता
जजन्ते श्रद्धयान्विताः ते अपि मामेव कौन्तेय यजन्ति अविधिपूर्वकम् अहं हि सर्वयज्ञानां भोक्ता च प्रभुरेव च न तु माम् अभिजानान्ते तत्त्वेनातश्चवन्ति ते यान्ति देवव्रता देवान् पितॄन् जानते पितृव्रताः भूतानि जानति भूतेज्या यान्ति मज्जाजिनो अपि मां पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः यत् करोसि यत् अश्नासि यद् जुहोसि ददासि यद् तत् तपस्यसि कौन्तेय तत्कुरुष्व मदर्पणम् शुभाशुभफलैरेवं मोक्षसे कर्मबन्धनैः संन्यासयुगयुक्तात्मा विमुक्तो मामुपेष्यसि समोऽहं सर्वभूतेषु न मे देश्यो अस्ति न प्रियः ये भजन्ति तु मां भक्त्या मयि तेषु चाप्यहम् अपि चेत् सुदुराचारो भजते माम् अनन्यभाग साधुरेव समन्तव्यहं सम्यक् व्यवसितो हि सः क्षिप्रं भवति धर्मात्मा शश्वत शांति निगच्छति कौन्तेय प्रतिजानीहि न मे भक्तः प्रणश्यति मां हि पार्थ विपश्रित्य यपि स्युः पापयोनयः स्त्रियो वैश्यास्तथा शूद्रा स्ते अपि यान्ति परां गतिं किं पुनर्ब्रह्मणः पुण्या भक्त्या राजर्षयस्तथा अनित्यमसुखं लोकम् इमं प्राप्य भजस्व मां मन्मना भव मद्भक्तो मज्जाजी मां नमस्कुरु मामे वेश्यसि युक्तेवम् आत्मानं मत्परायणाम् ओम तत्सदिति श्रीमद्भगवद्गीतासूपनिषत्सु ब्रह्म विद्यायां योगशास्त्रे श्रीकृष्णार्जुन संवादे राजविद्या राजगुह्ययोगनामो नवमोऽध्यायः कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। हरे कृष्ण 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 हरे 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 राम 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 हरे हरे। प्रातःकालीन पारायण में हमारा नवम अध्याय तक संपूर्ण हुआ। सांध्यकालीन पारायण में पुनः 10वें अध्याय से अष्टादश पारायण करेंगे। हरे कृष्ण।